सीतापते राम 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 श्री राम नाम संकीर्तन की जय। गोपिका जीवन स्मरण गोविंद गोविंद जय जानकीकांत स्मरण जय जय राम राम हर हर नम पार्वती पदे हर महादेवा सिद्धि विनायक स्वामी की जय। आंजनेय स्वामी की जय। सद्गुरु महाराज की जय। सकल साधु मंडली की जय। प्रहलाद नारद पराशर पुंडरीक व्यास अंबरीश शुक सौनक भीष्मदाल्प्यान् रुक्मांगद अर्जुन वसिष्ठ विभीषणादीन पुण्यानिमान परम बाहवदान स्मरामि। श्री प्रेमिकेंद्र सद्गुरु महाराज की जय। श्री ब्रह्मश्री सुंदरकुमार स्वामी की जय। सकल साधु मंडली की जय। सीता लक्ष्मण भरत शत्रुघ्न हनुमत समेत श्री रामचंद्र परब्रह्मणे नमः। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो नारायणाय। ओम नमो नारायणाय। ओम नमो नारायणाय। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वागीसत्यः सुमनसः सर्वार्थानाम् उपक्रमे यं नत्वा कृतकृत्यः स्युः तं नमामि गजाननं। द्वैर्भिर्युक्ता चतुर्भिः स्फटिकमणिम् अयमक्षमालां तदान हस्तेन इहेन पद्मं सिरमपि च सुखं पुस्तकं चापरेण वासकुन्तेन्द्र शङ्खस्फटिकमणिनिभा भासमान असमान सामे वाग्देवदेयं निवसतु वदने सर्वदा सुप्रसन्ना। पूजन्तं राम रामेति मधुरं मधुराक्षरमारुह्य कविता शगवन्ते वाल्मीकि कोकिलं। जन्मात्यस्य यदो अन्वयात् इतरतश्च अर्थेषु अभिज्ञस्वराट् तेने ब्रह्म हृदय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यदा विनिमयः यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोजितकैतवो अत्र वर्मो निर्मत्सराणां सदां वेद्यं वास्तवम् अत्र वस्तु शिवदं तावत्रय उन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सत्यो हृदि अवरुध्यते अत्र गतिभिः शुश्रूषिभिस्तक्षणात् निगमकल्पतरोर्कलितं फलं शुगमुखाद् अमृतद्रवसंयुतं पिबद भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः यं प्रव्रजन्तमनुपेदमभेदकृत्यं त्वयि वायनो विरहकातर आजुहाव पत्पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिम् आनतोऽस्मि। यस्वानुभावम् अखिलश्रुतिसारं येहम् अध्यात्मदीपम् अदितिदर्शदां तमोन्तं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुम् उपयामि गुरुं मुनीनां। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयम् उदीरयेत्। कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रिये। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परं। राम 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 राम। ஸ்ரீயப்பதியான சீதாராமுடைய பூர்ண அனுகிரக விசேஷத்தில் நடந்து வரக்கூடிய இந்த ஸ்ரீமத் பாகவதம் மூலப்பாராயண யஜ்ஞத்தில் ஸ்ரீமத் பாகவதம் மூலப்பாராயணம் யஜ்ஞத்தில் சப்தாகம் முறைப்படி ஸ்ரீமத் பாகவத மாகாத்மியம் பத்மபுராணத்தில் 6 அத்தியாயம் பாராயணம் பண்ணலாம். மூலப்பாராயணம்
ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महात्म्यम। कृष्णं नारायणं वन्दे, कृष्णं वन्दे कृष्णं नारायणं वन्दे, कृष्णं वन्दे व्रजप्रियं, कृष्णं द्वैपायनं वन्दे, कृष्णं वन्दे। श्रीमद्भागवत महात्म्यम। कृष्णं नारायणं वन्दे, कृष्णं वन्दे व्रजप्रियं, कृष्णं द्वैपायनं वन्दे, कृष्णं वन्दे प्रदासुदम्। अथ प्रथमोऽध्यायः। सच्चिदानन्तरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं त्वयिपायनो विरहकादर आजुहाव। पुत्रेद तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषे सूतमासीनम् अभिवाद्य महामतिं कथामृतरसास्वाद कुशलः श्रवणः प्रवित्। श्रवणुवाच। अज्ञानत्वान्त विध्वंसकोटिसूर्यसमप्रभ सूदाख्याहि कदासारं मम कर्णरसायनं भक्तिज्ञान विराहप्त विवेक वर्तते महान्। मायान्मोहनिरासश्च वैष्णवैः क्रियते कथं यः घोरे खलो प्रायो जीवश्च असुरतां गतः क्लेशाक्रान्तस्य तस्यैव शोधने किं परायणं। श्रेयसां यद्भवेश्रेयः पावनानां च पावनं कृष्णप्राप्तिकरं शश्वत् साधनं तत्पदाधुना। चिन्तामणिर्लोकसुखं सुरत्रुः स्वर्गसम्पदं प्रयच्छति गुरुप्रीत वैकुण्ठं यो हि दुर्लभम्। सोदवाच। प्रीतिशौनकचित्तेद ह्यदो वच्मि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनं भक्त्योगवर्तनव्यश्च कृष्णसन्तोषहेतुकं तदहं दे अभिधास्यामि सावधानतया शृणु। कालव्याळमुखक्रासत्रासनिर्नाशहेतवे श्रीमद्भागवतं शास्त्रं खलु कीरेण भाषितं एतस्मात् अपरं किञ्चित् मनःशुद्ध्यै न विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। परीक्षिते कथां वक्तुं सभायां संस्थिते सुखे सुधाकुम्भं गृहीत्वैव देवास्तत्र समागमन् सुखं नत्वा वदन् सर्वे स्वकार्यकुशलासुराः कदा सुधां प्रयच्छस्व गृहीत्वैव सुधामिमाम्। एवं विनिमये जादे सुधा राज्ञपर्वीयतां प्रपास्यामः वयं सर्वे श्रीमद्भागवतामृतं क्व सुधा क्व कदा लोके क्व काच क्व मणिर्महान् ब्रह्मराधो विचार्य एवं तदा देवान् जहासः अवक्तांश्च विज्ञाय न तदौ स कथामृतं श्रीमद्भागवती वार्ता सुराणामपि दुर्लभा। राज्ञमोक्षं तदा वीक्ष्य पुरा दादावे विस्मितः सत्यलोकतुलां बत्वा सोदर बत्वा तोलयत् साधनाञ्जत बत्वा तोलयत् साधनान्यजः लघुन्यानि जातानि गौरवेण इदं महत्। तदा ऋषिगणाः सर्वे विस्मयं परमं ययुः। मेणिरे भगवद्रूपं शास्त्रं भागवतं खलु पठनात् श्रवणात् सत्यवैकुण्ठफलदायकं शब्दहेन श्रुतं चैतत् सर्वदा मुक्तिदायकं सनकाद्यैः पुरा प्रोक्तं नारदाय दयापरिः यद्यविब्रह्मसम्बन्धात् श्रुतमेतत् सुरर्षिणा शब्दाः श्रवणविधिः कुमारस्तस्य भाषितः। शृणुवाच। लोकविग्रहमुक्तस्य नारदस्य अस्तिरस्य च विधिश्रवे कुतप्रीतिः संयोगः कुत्रदित् सः। सुदवाच। अत्र कीर्तयिष्यामि भक्तियुक्तं गदानघं सुखेन मम यत्प्रोक्तं रहस्यं विचार्य च एकदा हि विशालायां सत्त्वा ऋषियामलः सत्सङ्गात्तं समायादा तत्र तत्र नारदं मेणिरे भगवद्रूपं शास्त्रं भागवतं खलु पठनात् श्रवणात् सत्यवैकुण्ठफलदायकं शब्दहेन श्रुतं चैतत् सर्वदा मुक्तिदायकं सनकाद्यैः पुरा प्रोक्तं नारदाय दयापरिः यद्यपि ब्रह्मसम्बन्धात् श्रुतम् एतत् सुरर्षिणा शब्दः श्रवणविधिः कुमारस्तस्य भाषितः। शृणुवाच। लोकविग्रहमुक्तस्य नारदस्य अस्तिरस्य च विधिश्रवे कुतप्रीतिः संयोगः कुत्रदित् सः। सुदवाच। अत्र कीर्तयिष्यामि भक्तियुक्तं कदानघं सुखेन मम यत्प्रोक्तं रहस्यं विचार्य च एकदा हि विशालायां चत्वारः ऋषयामलः सत्सङ्गात्तं समायादा तत्र नारदं कुमारवचुः कथं ब्रह्मद्य नमः कुतश्चिन्तादुरो भवान् त्वरितं गम्यते कुत्र कुतश्चाहमनं तव। इदानीं शून्यचित्तोऽसि कथवित्तो यदा जनः तवेदमुक्तसङ्गस्य नोचितं वद कारणम्। नारदवाच। अहं तु पृथिवीं यादो ज्ञात्वा सर्वोत्तममिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं गुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवम् अधिष्ठितेषु ब्रह्ममाणिकस्ततः न पश्यं कुत्रचित् चर्म मनस्सन्तोषकारकं कलिना अधर्ममित्रेण दरेयं बाधितादुना सत्यं नास्ति तपःशौचं दयादानं न विद्यते उदरं वरिणो जीवा परागः कूढभाषिणः मन्ता सुमन्तमदयो मन्दवाक्यः उपत्रुताः पाखण्डनिरता सन्तो विरक्ता सबरिग्रहः तरुणी प्रबुधा गेहे श्यालुः बुद्धिदायकः कन्या विक्रयिणो लोभ तम्बदीनां च कल्कनम् आश्रम यमणैरुत्ताः तीर्थानि सरितस्तदा देवदा यदनान् यत्र दुष्टे नष्टानि पुरुषः न योगि नैव सिद्धवा न ज्ञानि सत्कुर्यो नरः कलिदावाणले नात्य पुमानर्हद्यादनां
खलिदामणिले नत्यं साधनभस्मतां कदम अट्टशोला जनपदः शिवशोलात्पिजादिः कामिन्यः केशशोलिन्यः सम्भवन्ति कलाभिः एवं पश्यन् कलेदोषन् पर्यटन् अवनिमहं यामनं तडमावण्णः यत्र लीला हरेरभुत् तत्राश्चर्य मया दृष्टं स्वयं तन्मनीश्वरः एकात् तरणे तत्र निषण्ण खिन्नमानस तत्ततो पतितौ पार्श्वे स्वसन्तो अचेतनं शुश्रूषन्ति प्रबोधन्ति हृदये च तयोः पुरः रसदीक्ष निरीक्षन्ति रक्षितार निजमबुः युज्यमाण सदस्त्रिभिः बोध्यमाण मुहुर्मुहुः दृष्ट्वा दूरात् कथः स्वाहं कौतुकेन तदन्तिकं मां दृष्ट्वा चोत्थिता बालविह्वल च प्रवित्वचः बालवाच भोभो साधक्षणं दृष्टमच्चिन्तामविनाशय दर्शनं दबलोकस्य सर्वदाहारं परं बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा वाक्यं भवेत् भूरि भवतो दर्शनं तदा नारदोवाच खासित्वं काव्यमोच्येम नार्य खा पद्मलोचनः पददेव सविस्तारं स्वस्य दुःखस्य कारणम् बालवाच अहं भक्तिरिधिख्यात इमो मे तनयो मधु ज्ञानवैराग्य नामौनो कालयोगेन जर्जरौ गङ्गात्य सदस्य मत्स्यपार्थं समागतः तथापि न च मे श्रयः सेविदायाः सुरैरपि इदानीं शृणुमत्पार्थं सच्चित्तस्त्वं तबोधन वार्ता मे वेदाब्जस्ति तां श्रुत्वा सुगमावः उद्बण्ण द्रविडे साकं वृत्तिं कर्णाटके कदा क्वचित् क्वचिन् महाराष्ट्रे गुज्जरे जीर्णतां कदा तत्र घोरे कलेर्योगात् पाखण्डे खण्डिताङ्गका दुर्बलाहं चिरं यादा पुत्राप्यं सखमन्ददां वृन्दावनं पुनः प्राप्य नवीनैव स्वरूपिणी जादाहं युवती सम्यक् पृष्ठरूपात् साम्प्रतं इमौ सैतावत्र सुधमे क्लिश्यतः श्रमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया जरडत्वं समायादो तेन दुःखेन दुःखिता साहं तु तरुणी कस्मात् सुधौ वृत्तौ इमौ कुतः प्रयाणं सकचारित्वात् त्वैवरित्यं कुतस्थितं गढते झरडामादा तरुणौ तनयाविधि अथ शोचामि चात्मानं विस्मया विष्टमानस पदयोगनिधे धीमन्ने कारणं चात्र किं भवेत् नारदोवाच ज्ञानेनात्मनि पश्यामि सर्वमेतद्दवाणके न विषादस्त्वया कार्यो हरिशन्दे करिष्यति सुदुवाच क्षणमात्रेण तक्त्यात्मवाक्यमोचमणीश्वरः नारदोवाच शृणुष्व पहिता बाले युहोऽयं दारुणकलिः ध्यानवृत्तसदाचारो योगमार्गस्तवांसि च जना अकासुरायन्ते शाट्यदुष्कर्मकारिणः इह सन्तो विषिदन्ति प्रहृष्यन्ति हि असाधवः तत्ते धैर्यं तु यो धीमान् स धीरपण्डितादव अस्पृश्य अनर्वलोक्येयं शेषभारगरीधर वर्षे वर्षे क्रमज्जात मङ्गलं नाभिदृश्यते नत्वमपि सुधे साकं कोऽपि पश्यति साम्प्रतम् उपेक्षिता अनुरागन्तर्जरत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्त्वं तरुणी नव धन्यं वृन्दावनं देन भक्तिनृत्यति यत्र च आत्मैव ग्राहका भावन्न जरामपि मुञ्चत किञ्चित् आत्मसुखेन यः प्रसुप्तिर्मन्यते आणयोः पदं परीक्षिता राज्ञा स्थापितं हसिचिकलिः परिषत् भक्तिर्वाच कथं परीक्षिता राज्ञा स्थापितो हि अशुचिकलिः प्रवृत्तेतु खलु सर्वसार कुत्र गतो महान् करुणाभरेण हरिणाभ्यधर्म कथमीक्ष्यते इममे संशयं चिन्तित्वा च सुखितस्म्यहं नारदोवाच यदि पृष्टस्त्वया बाले प्रेमद श्रवणं कुरु सर्वं वक्ष्यामि देवत्रे कष्मलं ते गमिष्यति यदा मुहन्त भगवान् अस्मान् त्यक्त्वा स्वपदं गतः तद्दिनात् कलिरायातः सर्वसाधनबाधकः दृष्टा दैक्वजये याज्ञाधीनमश्चरणं गतः न मया मारणीय अयं सारङ्ग एव सारभुक् यत्फलं नास्ति तपसा न योगेन समाधिना तत्फलं लभते सम्यक् खलु केशविकीर्तनात् एकाकारं खलिं दृष्ट्वा सारवत् सारणीरसं विष्णुराद स्थापितवान् खलिजानं सुखाय च कुकर्माचरणात् सारः सर्वदा निर्गताधुना पदार्था संस्थिता भूमौ बीजहीनस्तुषा यदा विप्रबाहवती वार्ता गेहे गेहे जने जने खारित गणलोभेन कदा सारस्तदोगतः अत्युक्रभूरिघर्माणो नास्तिका रौरवा जनः ते अभितिष्ठन्ति तेषु तीर्थसारस्तदोगतः कामक्रोधमहालोभदृष्टा व्याकुलचेतसः ते अभितिष्ठन्ति तपसि तपस्तारस्तदोगतः मनसश्च अजया लोभात् तम्बात् पाखण्डसंशयात् सहस्राणप्यसनाश्चैव ध्यानयोः बलं कदम् पंडितास्तु कलत्रेण रमन्ते महिषा इव पुत्रस्योत्पादने दक्ष अदक्ष मुक्तिसाधने न हि वैष्णवदा कुत्र सम्प्रदाय पुरत्सरा एवं प्रलयदं प्राप्त वस्तुसार स्थले स्थले अयं तु युगधर्मो हि वर्तते कस्य दूषणम् अधस्तु पुण्डरीकाक्षः सखदे निकटे स्थितः सुदवाच इति तद्वचनं श्रुत्वा विस्मयं परमं गदा भक्तिरुच वचो भूयः श्रूयतं तस्य शौनक भक्तिर्वाच सुरक्षत्वं हि धन्योऽसि मद्वाक्येन समागतः साधनं दर्शनं लगे सर्वसिद्धिकरं परं जयति जगति मायां यस्य कायादवस्थे वचनरचनं वेगं केवलं च आकलय्य ध्रुवपदमपि यादो यत्कृपादो ध्रुव अयं सकलकुशलपात्रं ब्रह्मपुत्रं न दास्मि इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये भक्तिनारदसमागमो नाम प्रथमाध्यायः। श्री नमः शर्म नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द। श्री हरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द। आज तृतीय अध्याय जय जानिकांत स्मरण जय जय राम राम आंजनेय स्वामी की जय।
अदत्विदीयध्यायः नारदवाच वृथा खेदयसे बाल्यः अहो चिन्तादुरागतं श्रीकृष्णचरणाम्बोजं स्मरदुःखं गमिष्यति द्रौपदीच्च परित्राद येन गौरवकश्मलात् पालितगोपसुन्दर्यः स कृष्ण क्वापि न गतः त्वं तु भक्तिप्रिया तस्य सततं प्राणोदादिका त्वया हुतस्तु भगवान् यादिने च गृहेष्वपि सत्यादित्रयुगे बोधवैराग्यमुक्तिसाधको करोतु केवला भक्तिब्रह्मसायुज्यकारिणी यदि नश्यत्य शत्रुपं त्वां ससर्जः परमानन्दचिन्मध्यः सुन्दरीं कृष्णवल्लभां पद्माञ्जलिं त्वया पृष्टं किं करोमीति चैकदा त्वां तथा आज्ञापयत् कृष्णमद्भक्तान् पोषयति च अङ्गीकृतं त्वया तत्त्वे प्रसन्न अभूत् हरिस्तदा मुक्तिं दासीं ततो दुःखिं ज्ञानवैराग्यं काव्यमो पोषणं स्वेन रूपेण वैकुण्ठे त्वं करोषि च ओम भक्तविभोषाय छायारूपं त्वया कृतम् मुक्तिं ज्ञानं विरक्तं च सकर्त्वा गदाभविः कृतादित्वापरस्क्यान्तं महानन्तेन संस्थिता फलो मुक्तिः स्वयं प्राप्ता भागण्डमयपीडिता तदाक्त्या कदा शीघ्रं वैकुण्ठं पुनरेव सा स्मृता त्वयापि छात्रैव मुक्तिरायादि च पुत्रकृत्य त्वयमच्च पार्श्वे स्वस्यैव रक्षितौ उपेक्षाद खलु मन्तव वृत्तौ जादौ सुतौ तव तदापि चिन्तां मुञ्चत्वम् उपायं चिन्तयाम्यहं हरिणा सदृशकोऽपि युगो नास्ति वरानने तस्मिंस्तां स्थापयिष्यामि गेहे गेहे जने जने अन्यधर्मं तिरस्कृत्य पुरस्कृत्य महोत्सवान् तदा नाहं हरे दासो लोहे त्वां न प्रवर्तये तदन्विताश्च ये जीवः भविष्यन्ति कलाभिः पाविनपि गमिष्यन्ति निर्भयं कृष्णमन्दिरं येषां चित्ते वसत् भक्तिः सर्वदा प्रेमरूपिणी नदे पश्यन्ति कीनाशं स्वप्ने ब्राह्मणमूर्तयः न प्रेतनपसा च वा राक्षसो वा असुर अपि वा भक्तियुक्तमनस्कानं स्पर्शनेन प्रभुर्पपेत् न तपभिर्न वेदश्च न ज्ञानेनापि कर्मणः हरिः शक्तिते भक्त्या प्रमाणं तत्र कोऽपिका ऋणां जन्मसहस्रेण भक्तो प्रीतिः जायते कलो भक्तिः भक्त्या कृष्णपुरस्थितः भक्तिद्रोह करा यचदे सीदंति जगत्रये दुख दुर्वासा दुःखमापणः पुरा भक्तविनन्तकः अलम हृदय अलम तीर्थहि अलम योगैर अलम अघहि अलम ज्ञान कथा लाभिः भक्तिरेखैव मुक्तिदा सुदोवाच इति नारद निर्णीतं स्वमाहात्म्यं संज्ञस सर्वांगपुष्टि संयुक्त नारदं वाक्यमुपरवित्ते भक्तिर्वाच अहो नारद धन्योऽसि प्रीतिस्ते मयि निश्चला न कदाचित् विमुञ्चामि चित्ते स्थास्यामि सर्वदा कृपालना त्वया साधुमद्बाधात् वंशितक्षणन्ते पुत्रयोश्चेदना नास्ति ततो बोधय सुदोवाच तस्यावश समागद्य कारुण्यं नारदगतः त्वयोर्बोधनम् आरेभे कराग्रेण विमर्तयन् मुखं संयोज्य कर्णान्ते शब्दमुच्चैः समुच्चरन् ज्ञानप्रभुत्यतां शीघ्रं रे वैराग्यप्रभुत्यतां वेदवेदान्तकोशस्य गीतापाठिर्मुहुर्मुहुः बोध्यमाणौ तथा तेन कथञ्चित् चोत्थितौ बलात् नेत्र अनवलोकन्तौ जृम्बन्तौ सालसावुभौ भगवत्परितो प्रायः शुष्ककाष्ठसमाङ्गगौ शुक्षमदो निरीक्षैव पुनः स्वापपरायणं ऋषिछन्दापरो जातः किं विधेयमयेदि च अहो नित्र कथं जाति वृत्तत्वं च महत्तरं चिन्तयन्निधि गोविन्दं स्मारयामास भार्गव व्योमवाणी तथैवापुन्मा ऋषिगित्यदामिति उत्तमसफलस्य अयं भविष्यति न संशयः यत् तत्त्वं सत्कर्म श्रेत्वं सर्वं समाचरम् तद्य कर्मापि दास्यन्ति साधवः साधुभूषणः सत्कर्मणि कृते तस्मिन् सनित्रा वृत्तदानयोः कामेष्यति क्षणात् भक्तिः सर्वदा प्रसरिष्यति इत्याकाशवचः स्पष्टं तत्सर्वैरपि विश्रुतं नारदो विस्मयं लेभे नेतुं ज्ञातमिति ब्रुवन् नारदवाच अनया आकाशवान् याभिः कोप्यत्वेन निरूपितं किं वा तत्साधनं कार्यं येन कार्यं भवेत् तयोः कौ भविष्यन्ति सन्दस्तेः कथं दास्यन्ति साधनं मयात्र किं प्रकर्तव्यं यदुक्तव्यमुभाषया सुदवाच तत्र त्वापि संस्थाप्य निर्गोदन अर्धमुनिः तीर्थं मणिश्रम्य पृच्छन्मार्गे मुनीश्वरान् वृत्तान्तश्रूयते सर्वे किञ्चिन्यश्चित्य नोच्यते असत्यं केचन प्रोच्य दुर्ज्ञेयमिति चापरे मोख्यबोधस्तदान्येतु कियन्दस्तु पलायितः आहाकारो महान् असित्य त्रैलोक्यविस्मयावहः वेदवेदान्तकोशस्य गीतापाठिर्विबोधितं भक्तिज्ञानविरागाणां नोदुष्टत्रिकं यदा उपायनापुर अस्तीति कर्णे कर्णे अजपञ्चनाः योगिना नारदेनापि स्वयं न ज्ञायते तु यत् तत्कथं शक्यते वक्तुमितरैरिह मानुषैः एवं ऋषिगणैः पृष्टैर्निर्नियोक्तुं दुरासदं तदश्चन्तादुरस्वाद बदरिवनमागतः तपश्चरामि छात्रयति तदत्तं कृतनिश्चयः तावत् तदर्श पुरतः सनकादीन् मुनीश्वरान् कोटिसूर्यसमाभासन् उवाच मुनिसत्तमः नारदवाच इदानीं सुभूरिवाक्येन भवद्भिः सङ्गमाभवत् कुमारः प्रवतं शीघ्रं कृपां कृत्वा ममोपरि भवन्तु योगिनः सर्वे बुद्धिमन्तो बहुश्रुतः पञ्चहायन संयुक्तः पूर्वेषामपि पूर्वजः सदा वैकुण्ठनिलयः हरिकीर्तनतत्परः लीलामृतरसोन्मत्तः कदा मात्रैकजीविनः हरिशरणं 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 एवं हि नित्यं येषां मुखे वचः अधकालसमादिष्टा जरायुष्मन्न बाधते
येषां भ्रभङ्गमात्रेण द्वारबालो हरे सुपुरा मम निबदित सत्य कृपाद पुरं कदो अहोवाक्यस्य योगेन दर्शनं वदामिह अनुकृतस्तु कर्तव्यमयिदेन दयापरिः अशरीरगिरोक्तं यत्तत् किं साधनमुच्यताम् अनुष्ठेयं कथं तावत् प्रब्रुवन्तु सविस्तरं भक्तिज्ञानविराखाणं सुखमुत्पत्त्यते कथं स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः कुमारवचो मा चिन्तां कुरु देवर्षे हर्षं चित्ते समावह उपायसुखसत्य अत्र वर्तते पूर्व एव हि अहोणरदन्योऽसि विरक्तानां शिरोमणिः सदा श्रीकृष्णदासानाम् अग्रणी योगभास्करः तयि चित्रं न गन्तव्यं भक्त्यर्थमनुवर्तिनि घटदे कृष्णदासस्य भक्तिसंस्थापना सदा ऋषिभिर्बहवो लोके पन्थान् प्रकटीकृतः श्रमसात्यास्य ते सर्वे प्रायस्वर्गबलप्रदाः वैकुण्ठसाधकपन्थ सदुकोप्य हि वर्तते तस्योपदेष्टा पुरुषः प्राव्यो भक्तेन वाक्येन लप्यते सत्कर्म नवनिर्दिष्टं व्योमवाच तु यत्पुरा तदुच्यते शृणुष्वात्य सरसिद्धप्रसन्निधिः द्रव्यज्ञानस्तपो यज्ञ योगयज्ञ सदा परे स्वाध्याय ज्ञानयज्ञश्च तेदु कर्म विसूचकः सत्कर्मसूचको नूनं ज्ञानयज्ञस्पृतोपतिः श्रीमद्भागवतालाभः सदुगीतसुखादिभिः भक्तिज्ञानविराखाणं तद्घोषेण बलं महत् प्रदिश्यति त्वया कष्टं सुखं भक्तिर्भविष्यति प्रलयं हि गमिष्यन्ति श्रीमद्भागवतत्वनेः कलेर्दोष हिमे सर्वे सिंहशब्दात् मृगा इव ज्ञानवैराग्य संयुक्त भक्तिप्रेमरसावः प्रदिकेखं हृदिजनं ददत् क्रीडां करिष्यति नारदवाच वेदवेदान्तकोशस्य गीताबाणिः प्रबोधितं भक्तिज्ञानविराखाणं नवदर्शत्रिकं यदा श्रीमद्भागवतालाभ तत्कथं बोधमेष्यति तत्कथा सुत्वे तत्र श्लोके श्लोके पदे पदे चिन्तन्तु संशयं ज्ञानं भवन्तु अमोघदर्शनः विलम्बो नात्र कर्तव्य शरणागतवत्सलः कुमारवचोहं वेदोपनिषदां सारज्जादा बाहुवदि कथा अत्युत्तम तदो बाधि पृथक्बोध फलाकृतिः आमूलाक्रम असस्पष्ट नास्ते न स्वात्यते यदा सबूयः संपृथक्बोधः फले विश्वमनोहरः यदा दुक्ते स्थितं सर्वैः न साधुयुपकल्पते पृथक्बोधं हि तद्गर्भिं देवानां रसवत्तनं यक्षुणामपि मन्त्यान्तं शर्कराव्याप्य दृश्यते पृथक्बुधा च सा मिष्टा तदा बाहवदि कदा इदं बाहवदं नाम पुराणं ब्रह्मसंहितं भक्तिज्ञानविराखाणं स्थापनाय प्रकाशितं वेदान्तवेदसुष्णादि गीताय अभिकर्तरि परितापवदि व्यासे मुख्यति अज्ञानसागरे तथा त्वया पुरावक्तं चतुश्लोकसमन्वितं तदीय श्रवणात् सत्यो वै निर्बाध बादरायणः तत्र देवस्मयकेन यत् प्रश्नकरो भवान् श्रीमद्भागवतं श्राव्यं शोकदुःखविनाशनं नारदवाच यत्तर्शनं च विनिहन्ति अशुभानि सत्यः श्रेयस्तनोति भवदुःखदवार्तिदानां निःशेषशेषमुखकीतकदैकबाणः प्रेम प्रकाशकहृदये शरणं गतोऽस्मि भाग्योदयेन बहुजन्म समर्चितेन सत्सङ्गमं च लभते पुरुषो यदा वै अज्ञानहेतुकृतमोहमतान्तकारनाशं विदाय हि ततो उदयते विवेकः इति श्रीमद्पद्मपुराणे उत्तराखण्डे श्रीमद्भागवतमाहात्म्यं कुमारनारदसंवादो नाम तृतीय अध्यायः। श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरण गोविन्द गोविन्द। श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरण गोविन्द गोविन्द। अथ तृतीय अध्यायः। अथ तृतीय अध्यायः। नारदवाच ज्ञानयज्ञं करिष्यामि सुखशास्त्रकथोज्ज्वलं भक्तिज्ञानविराखाणं स्थापनार्थं प्रयत्नतः उत्तरकार्य मया यज्ञः स्थलं तत्पाच्यतामिह महिमा सुखशास्त्रस्य वक्तव्यवेदमार्गैः कियद्दिवसैः श्राव्यः श्रीमद्भागवति कदा कोविद सत्र कर्तव्य ममेदं पुरोवदामिदः कुमारवचुः शृणु नारद वक्ष्यामो विनम्राय विवेकिने गंगाद्वार समीपे तु तडम् आनन्तनामकं नाना ऋषिगणे दृष्टम देवसिद्धनिषेविदं नानादरु लतागिर्नं नवकोमलमालकं रम्यं एकान्तदेशस्थं हेमपद्मसुसौरभं यत्समीपस्थजीवाणं वैरं चेतसि न स्थितं ज्ञानयज्ञस्त्वया तत्र कर्तव्यह्यप्रयत्नतः अपूर्वरसरूपाच्च कदा तत्र भविष्यति पुरस्तं निर्बलं चैव जराजीर्णकलेवरं तत्त्वयं च पुरस्कृत्यः भक्तिस्तत्र गमिष्यति यत्र बाहवदि वार्त तत्र भक्त्याधिकं व्रजेत् कदा सप्तं समाकर्ण्य तत्रिकं तरुणायते सुदवाच एवमुक्त्वा कुमारस्ते नारदेन समं ततः गङ्गातडं समाचक्मः कदापाणय सत्परः यदा यादस्थलं ते तु तदा कोलाहलोऽप्यभूत् भूर्लोके देवलोके च ब्रह्मलोके तदैव च श्रीमद्भागवत पीयूषपाणाय रसलम्बडः तावन्तप्यायुः सर्वे प्रथमं ये च वैष्णवः बृहर्पशश्च श्रवणश्च गौतमम् एतादिति देवरादौ रामसदाकादिसुतश्च शाकुलो मुदण्डपुत्रार्थ पिप्पलादाः योगेश्वर व्यास पराशरौ च छायाशुको जाजलि दक्षिणमुख्यः सर्वेऽप्यमि मुनिगणा सखपुत्र शिष्या स्वस्त्रिभिरायुर्प्रादिप्रणयेन युक्तः वेदान्तानिश्च वेदाश्च मन्त्रतन्त्राः समूर्तयः मन्त्रास्तन्त्राः समूर्तयः दशशब्दपुराणानि षट्शास्त्राणि तदा युयुः
अंगात्य सदस्तत्र पुष्करादिसरांश च क्षेत्राणि सदृश सर्व दण्डकादिबाणानि च नखादिगयस्तत्र देवहत्रवदानवः मरुत्वा तत्र नायादन् मृगौ सम्बोध्य तान् चाणयत् दीक्षित नारदेनाद तत्तमासनम् उत्तमं कुमारवन्दिता सर्वे निषेधुः कृष्णतत्पराः वैष्णवाश्च विरक्ताश्च न्यासिनोत मर्मचारिणः मुखभागे स्थितास्ते च तदग्रे नारदस्थितः एकभागे ऋषिगणास्तदन्यत्र दिवोकसः वेदोपनिषदः अन्यत्र तीर्थान्यत्र स्त्रियान्यतः जय शब्द नम शब्द संगस्तदैव च श्रुतराजप्रसूनानं शिक्षेप्य सुमहानबुद्धे विमानानि समारुह्य कियन्तु देवनायकः अल्पवृक्षप्रसूनैस्तान् सर्वांस्तत्र समागिरन् सुदोवाच एवं देषु एकचित्तेषु श्रीमद्भागवतस्य च माहात्म्यमुच्यते स्पष्टं नारदाय महात्मने कुमारावुचः अदति वर्ण्यते अस्माभिः महिमा सुखशास्त्रजः यस्य श्रवणमात्रेण मुक्तिकालदले स्थिता सदा सेव्य श्रीमद्भागवती कदा यस्याः श्रवणमात्रेण हरिचित्तं समाश्रयेत् ग्रन्थ अष्टादशसहस्रो द्वादशस्कन्धसंहितः परिषत्सुखसम्पदः शृणु भागवतं च यत्तत् तावत् संसारचक्रास्मिन् भ्रमदे अन्त्यानतः पुमान् यावत् कर्णकथा नास्ति सुखशास्त्रकथाक्षणं किं सदैव बहुभिः शास्त्रैः पुराणस्य भ्रमावहिः एकं भागवतं शास्त्रमुक्तिदानेन गर्जति कदा भागवतस्यापि नित्यं भवति यत्गृहे तद्गृहं तीर्थरूपं हि वसतां पापनाशनम् अश्वमेधसहस्राणि वाजपेयशतानि च सुखशास्त्रकथा याच कलां नासन्ति षोडशीं तावत् पापानि देहेऽस्मिन् निवसन्ति तपोधनः यावन्न श्रूयते सम्यक् श्रीमद्भागवतं न रहि न गंगा न गया काशी पुष्करं न प्रयागकं न गंगा न गया काशी पुष्कर न गंगा न गया काशी पुष्करं न प्रयागकं सुखशास्त्रकथा याच फलेन समदां नयते श्लोकात्मं श्लोकपादं वा नित्यं भागवतत्वं पठस्व स्वमुखेन यदेच्छसि परां गतिं वेदादिर्वेदमादाच्य पौरुषं सूक्तमेव च त्रयी भागवतं चैव द्वादशाक्षरी एव च द्वादशात्मप्रयाग च कालसंवत्सरात्मकः ब्राह्मणश्चाग्निहोत्रं च सुरभित् द्वादशी तदा परस्य वसन्तस्य पुरुषोत्तम एव च एदृशं तत्त्वप्राज्ञेन न पृथग्भावयिष्यते यश्च भागवतं शास्त्रं वाचयेत् तत्त्वनिशं जन्मकोटि कृतं पापं नश्यते नात्र संशयः श्लोकात्मं श्लोकपादं वा पठेत् भागवतं च यः नित्यं पुण्यम् अवाप्नोति राजसूय अश्वमेधयोः उक्तं भागवतं नित्यं कृतं च हरिचिन्तनं तुलसीपोषणं चैव धेनूनां सेवनं समम् अन्तकाले तु येनैव श्रूयते सुखशास्त्रवाक् परित्यदस्यैव वैकुण्ठं गोविन्दः अपि प्रयच्छति एवं सिंहयुधं चैतत् वैष्णवाय तथादि च कृष्णेन सकसायुज्यं च पुमान् लभते ध्रुवम् आजन्ममात्रमपि येन षडेन किञ्चित् चित्तं विधाय सुखशास्त्रकथानपीत चाण्डालवश्च करवत् पदतेन निदं निमित्य स्वजन्म जननी जनिदुःखभाजा जीवश्च वो निगदितः सदुपापकर्मा येन श्रुतमसुखकथा वचनं न किञ्चित् दिक्तं नरं पशुसमं भुविपारुरूपम् एवं वदन्ति दिविदेव समाजमुख्याः दुर्लभेव कदा लोके श्रीमद्भागवतोद्भव कोटिजन्मसमुत्थेन पुण्यनैव तु लप्यते कोटिजन्मसमुत्थेन पुण्यनैव तु लप्यते देनयोहनिधे श्रीमन्नस्तोदव्या स प्रयत्नतः दिनानां नियमो नास्ति सर्वदा श्रवणं मदं सत्येन ब्रह्मचर्येण सर्वदा श्रवणं मदम् आसक्यत्वात् खलु भौत्य विशेषो अत्रस्काक्ष्या मनोवृत्तिचयश्चैव नियमाचरणं तथा तेषां कर्तुम् असक्यत्वात् शब्दः श्रवणं मदम् स तद्श्रवणे नित्यम् आहितावत्ति यत्फलं तत्फलं सुखदेवेन शब्दः श्रवणे कृतम् अर्थश्च अजयात् रोगात् पुंसां चैव आयुष्यक्षयात् कलेर्दोषभहत्वाश्च शब्दः श्रवणं मदम् यत्फलं नास्ति तपसा न योगेन समाधिना अनायासेन तत्सर्वं शब्दः श्रवणे लभेत् यज्ञात् गर्जति शब्दः गर्जति व्रतात् तपसो गर्जति वृत्तिः तीर्था नित्यं हि गर्जति योगात् गर्जति शब्दः ध्यानात् ज्ञानश्च गर्जति किं ब्रह्म गर्जनं तस्य रे गर्जति शृणुवाच साश्चर्यं एतत् कथितं कथानकं ज्ञानादिधर्माणां विकणय्य सम्प्रदं निश्चयसे भागवतं पुराणं जातं कुतयोः विदादिसूचकं सुदोवाच यदा कृष्णो तरां त्यक्त्वा स्वपदं कन्तुमुत्थितः एकादशं परिश्रुत्याप्युत्तवो वाक्यमब्रवीत् वाक्यमब्रवीत् उवाच त्वं तु यास्यसि गोविन्दभक्तकार्यं विधाय च मच्चित्ते महति चिन्तां तां श्रुत्वा सुखमावह आहुदायं कलिर्घोरो भविष्यन्ति पुनः कलह तत्सङ्गेनैव सन्तोभिः गमिष्यन्ति उक्कृतां दुदता तदा भारवதி भूमिर्घोरभूयं कमाश्रयत् अन्यो न दृश्यते दादा तत्कमललोचन असत्सुतयं कृत्वा भक्तवत्सलमाव्रज भक्तात्वं सकुणो जात निराहाराभिचिन्मयः तद्वियोगनिधे भक्तः कथं स्थास्यन्ति भूतले निर्गुणोपासने कष्टमद किञ्चित् विचार्य इत्युत वचः श्रुत्वा प्रभासे अचिन्तयत् हरिः भक्ताबडम्बनार्थाय किं विधेयमयति च स्वकीयं यद्भवेत् तेजस्तश्च बाहवते दत्ते तिरोधाय प्रविष्टोऽयं
श्रीमद्भागवतार्णवं ध्यानय्य वाङ्मयी मूर्ति प्रत्यक्ष वर्तते हरिः श्रवणत्व श्रवणत्व पाठ दर्शनात् पावनाशिनी शब्दः श्रवणं तेन सर्वेप्यधिकं कृतं साधनानि तिरस्कृत्य खलु धर्मायमीरितः दुःख दारिद्र्य दौर्भाग्य पाप प्रक्षालनाय च कामक्रोध जयातिभिः हलो धर्म अयमीरितः अन्यदा वैष्णवी माया देवैरपि सुदश्च कथं त्याज्य भवेत् बुभिः शब्दाः अदप्रकीर्तितः सुदवाच एवं नखाः श्रवणवृधर्मे प्रकाश्यमाणे ऋषिभिः सभायाम् आश्चर्यम् एकं समभूत् तदानीं तदुच्यते संशृणुसौणगत्वं भक्तिसुदौ तरुणदुहित्वा प्रेमिकरूपा सकसाभिरासीत् श्रीकृष्ण गोविन्द हरे मुरारे नादेति नामानि मुहुर्वदन्ति तां चाकतां बाहवदात्तपोषं सुचारवेषं सदृशो सदस्यः कथं प्रविष्ट कथमागधेयं मध्यमुनिनां विधितर्कयन्तः ओचकुमारवचनं तदानीं कदा ततो निष्पदितादुनेयम् एवं गिरसा ससुता निसंज्ञः सदकुमारं निचकादनम्रा भक्तिर्वाच भवद्भिरतैव तदास्मि पुष्टा खलिप्रणष्टापि कथारसेन पाहं दृष्टामि अधुना ब्रुवन्तु ब्राह्मा इदं तां किलमुचरिते भक्तेषु गोविन्द स्वरूपकर्त्री प्रेमिकदत्री भवरोगहन्त्री सात्वं च दिष्टस्व सुधैर्य संश्रया निरन्तरं वैष्णवमानसानि कदा विदोषा खलिजा इमे त्वं द्रष्टुं शक्ता प्रभुः अभिलोके एवं तदाज्ञावसरे अभिभक्तिस्तदा दुषन्न हरिता सचित्ते सकलभुवनमध्ये निर्धनास्त्यभिधन्या निवसति हृदि येषां श्रीहरिर्भक्तिरेका हरिरभिनिचलोकं सर्वदा दोविहाय प्रविशति हृदिदेशं भक्तिसूत्रवणतः प्रोमत्यदेकमधिकं महिमानं एवं ब्रह्मात्मकस्य भुवि बाह्वदापि तस्य यत्संशयान् निगदिते लभते स्वभक्ता श्रोतापि कृष्णसमदमलमन्यधर्मिः इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये भक्तिकष्टनिवर्तनं नाम तृतीयोऽध्यायः। श्री नमः शरण नमः गोविन्दस्मरण गोविन्द गोविन्द राम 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 राम। अथ चतुर्थोऽध्यायः। सूतोवाच अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमलौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमालिकनश्यामः पीतवासमनोहरः काञ्चीकलापरुचिरो रसन्मुकुटकुण्डलः श्रीमङ्गललितश्चारु कौस्तुभेन विराजितः कोटिमन्मथलावण्यो हरिचन्दनसच्चितः परमानंद चिन्मूर्ति मधुरो मुरलीधरः आविवेश स्वभक्तानां हृदयानि अमलानि च वैकुण्ठवासिनो ये च वैष्णवा उत्तवादिः तत्कथा श्रवणार्थं ते गूढरूपेण संस्थिता तदा जय जय रावो रसपुष्टिरलौकिकी चूर्णप्रसन्नवष्टिश्च मुखशङ्करवाप्यभूत् तत्सभा संस्थितानां च विदेहके हात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थं नारदवाक्यमुपृवित् अलौकिक अयं महिमा स्मृणीश्वरः शब्दः जन्यात्य विलोकितमयः मूढाशराये पशुपक्षिणात्र सर्वे अपि तत्त्व निष्पापतमा भवन्ति अदोन्द्रलोकिनानि नास्ति किञ्चित् चित्तस्य शोधाय खलो पवित्रम् अहोगविध्वंसकरं तदैव कदा समानं भुवि नास्ति चान्यत् के विशित्यन्ते वदन्तु मह्यम शब्दः यज्ञेन कदामयेन कृपालुविलोकहितं विचार्य प्रकाशितकोऽपि नवीनमार्गः कुमार ऊचुः ये मानवा पापकृतस्तु सर्वदा सदा निर्दुराचाररदा विमर्गः क्रोधाक्तिदक्ता कुटिलाश्च कामिनः शब्दः यज्ञेन खलो पुनन्ति ते सत्येन हीना पितृमातृदूषकाः तृष्णाकुलाश्चाश्रमधर्मवर्जितः ये तम्बिका मत्सरिणो विहिंसकाः शब्दः यज्ञेन खलो पुनन्ति ते पंचोक्रभाव छलसत्त्वकारिणः क्रूरा पिशाच इव निर्दयाश्च ये ब्रह्मस्वपुष्टा व्यभिचारकारिणः शब्दाः यज्ञेन खलो पुनन्ति ते कायेन वाचा मनसा विपादकं नित्यं प्रकुर्वन्ति षडा हठेन ये परस्वपुष्टा मणिना दुराशयः शब्दाः यज्ञेन खलो पुनन्ति ते अतदेखित इष्यामि इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानि प्रचायते तुंगपत्रतटे पूर्वम् अभूत्पत्तनम् उत्तमं यत्र वर्णस्वधर्मेण सत्यसत्कर्म तत्पराः आत्मदेव पुरे तस्मिन् सर्ववेद विशारदः शोधस्मातृष्णो तृतीय भास्करः भिक्षुव वित्तवां लोके तत्त्विका तुन्दली स्मृता स्ववाक्यस्थापिका नित्यं सुन्दरी सुकुलोद्भवा लोकवार्तरता गुरुरा प्रायेश्वर बहुजल्पिका सुरा च गृहकृत्येषु कृपणा कलहप्रिया एवं निवसत प्रेरणा दम्पत्यो रममाणयोः
एवं निवसदोत्प्रेम्णः तम्पत्यरमणयोः अर्थकामस्तयोरासन्न सुखाय तदा गधादिकं पश्चाधर्मः समारब्धः स्थाप्यं सन्तानहेतुभिः गोपहिरण्यवासंसि देनेभ्य क्षत सदा तृणात्तं धर्ममार्गेण प्राप्त्यं नीतं तदापि च न पुत्रणापि वा पुत्री ततः चिन्तादुरपुरुषम् एकदा सत्पुज दुःखात् गृहं त्यक्त्वा वनं गतः मध्याह्ने दूषितो जातस्तडाकं समुपेयिवान् पीत्वा जलं निषन्नस्तु प्रजा दुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्यासी कश्चिदागतः दृष्ट्वा पीतजलं तं तु विप्रो यादस्तदन्तिकं नत्वाच्च पादयोस्तस्य निष्प्रसन्न संस्थितः पुरः यदिरुवाच कथं पुरादिशे विप्रत्वं खादे चिन्ता बलीयसि वदत्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणं रावणोवाच किं ब्रवीमि ऋषे दुःखं पूर्वपापेन संचितं मदीयपूर्वजास्तोऽयं खभोष्णमुपो भुञ्चते मात्र नैव कृष्णन्ते प्रीत्या देवात् विजातयः प्रजा दुःखेन शून्यहं प्राणं त्यक्तुम् इहागतः दिग्जेवेदं प्रजाहीनं दिक्गृहं च प्रजां विना दिग्गणं चाणपत्यस्य दिक्कुलं सन्ततिं विना पाल्यते या मया देनः सावन्त्या सर्वदा भवेत् यो मया वेदवक्षः स्वाभिः पन्त्यत्वम् आश्रयेत् यत्परं मद्गृहायादं तस्य शीघ्रं विनश्यति निर्वाक्यस्याणपत्यस्य किमद जीवितेन दिमे एतत् सर्वदचैः तत्पार्श्वं दुःखपीडितः तदा तस्य यदश्चित्तं करुणापुत्रकरीयसि तद्बालाक्षरामालं च वाचयामास योगवान् सर्वं ज्ञात्वा यदि पश्चात् विप्रमुच्य सविस्तरम् यदुर्वाच मुञ्चक्ताण प्रजारूपं प्रदिष्टा कर्मणा गतिः विवेकं तु समासात्य त्यज संसारवासनं शृणु विप्रमयाद्यात्य प्रारब्धं तु विलोकितं शब्दजन्म अवधि तत्र पुत्रोपि नैव च सान्दते सकलो दुःखमवापाङ्गपुरा तथा रे मुञ्चात्य कुटुम्बाशं संन्यास सर्वदा सुखं ब्राह्मणवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि न चेत् त्यजाम्यहं प्राणस्तदग्रे शोकमुचितः पुत्रादिसुखैः न हयं संन्यासशुष्क एव हि गृहस्थसरसोर्लोके पुत्रपौत्रसमन्वितः पुत्रपौत्रसमन्वितः यदि विप्राग्रहं दृष्ट्वा प्राप्रवित्स तपोधन चित्रकेतकः कष्टमितिलेखं विभाजनता नैयास्यसि सुखं पुत्रात् यतः दैव हदोत्यमः अधो हडेन युक्तो असि चैत्यलं किं वदाम्यहं दास्याक्रं समालोक्य फलमेघं स तत्त्वान् इदं पक्षीय पत्न्यात्मं हतपुत्र भविष्यति सत्यं शौचं दयादानम् एकभक्तं तु भोजनम वर्षापदे स्वया कार्यम ध्यानपुत्रादिनिर्बलः एवमुक्त ययो योगी विप्रस्तु गृहमागतः पत्न्या बाणो फलं त्यक्त्वा दत्त्वा स्वयं यातस्तु कुत्रचित् धरणिकुटिलादस्य सत्याग्रे चरुरोधः अहो चिन्ता मोमोद्बन्नं फलं चाहं न पक्षये फलपक्षेण गर्भः स्यात् गर्भेण उदरवृत्तिता सर्वपक्षं तथा शक्तिर्गृहकार्यं कथं भवेत् दैवात् गाढि भुजेत् ग्रामे बलायेत् गर्भिणी कथं सुखं निवसेत् गर्भस्थं वक्षे कथम् उत्सृजेत् त्यजकचेदाखदो गर्भस्तदा मे मरणं भवेत् प्रसुतदारुणं दुःखं सुकुमारी कथं सखे अन्तायं भवि मयि सर्वस्व ननान्ता संहरेत् तदा सत्यशौचादि नियमो दुरारत्य सदृश्यते लालने पालने दुःखं प्रसुतायाश्च वर्तते अन्त्या वा विधवा नारी सुखिनी चेदि मे मदिः एवं कुदर्कयोगिनि तत्फलं नैव पक्षितमयि प्रत्यापृष्टं फलं भुक्तं चेदि तयेरिदम् एकदा भगिनी तस्य सत्गृहं स्वेच्छया आहता तदकृगदिदं सर्वं निर्चिन्तय महदिः मे दुर्बलादेन दुःखेन क्षणिजे कलवामि किं सा प्रवीण मम कल्प अस्ति तं दास्यामि प्रसुदितः तावत्कालं सकल्पेव गुप्तादिष्टगृहे सुखं वित्तं त्वं मत्पदयश्च सदे दास्यति बालकं षाण्मासिको मृतो बाल इति लोकः पदिष्यति तं बालं वशिष्यामि हे नित्यमाहत्य दे गृहे फलमर्पय्य देन्वैत्वं परिशात्रं तु समृतं तत्तदाचरितं सर्वं तदैव स्त्री स्वभावतः अधकालेन सा नारी प्रसूता बालकं तदा आनीय चलको बालमरहस्ये तुन्दुलीं तदौ तया च कथितं वत्रे प्रसूतः सुखमर्पकः लोकस्य सुखमुत्पन्नम् आत्मदेव प्रचोदयात् तदोदानं च त्यजादिप्यो जातकर्म विधाय च गीतपादित्र घोषो अभूत् तद्वारे मङ्गलं च बहु तत्र वाक्यं नास्ते कुचे मम अन्यस्तन्य निर्दुक्ता कथं पुष्णामि बालकम् अस्वसश्च प्रसूतायः मृदो बालस्तु वर्तते तामाहार्यं गृहे रक्ष साधवे अल्पं वशेष्यति पदिना तत्कृतं सर्वं पुत्ररक्षणे हेतवे पुत्रस्य तुन्दुकारीति नाम मात्र प्रतिष्ठितं त्रिमासे निर्गते छादसादेन शुशुभे अर्भुकं सर्वाङ्गसुन्दरं दिव्यं निर्मलं खड्गप्रभं दृष्ट्वा प्रसन्न विप्रस्तु संस्कारेण स्वयम् आदते मत्वाश्चर्यं जनाः सर्वे तदुक्षात्तं समागतः वाक्योदय अधुना जातः आत्मदेवस्थे पश्यते तेन बालप्रसुतस्तु देवरूपेति कौतुकं न ज्ञानं तत्र कस्यन्तु केनापि विधियोगतः गोकर्णं त्वं
सुदम दृष्टा क्वकर्णम नाम चाकरत्व विकयत् कालेन तौ जादौ करुणौ तनया बुभौ क्वकर्ण पंडितो ज्ञानी बुदंतकारी महाकलः स्नान शौच क्रियाहीनो दुर्पक्षिक्रोधवर्तिनः दुष्परिग्रह कर्ता च सवहस्तेन भोजनं चौर सर्वजनत्वेष परवेस्म प्रदीपकः आलनयार्पकान् धृत्वा सत्यकोपे न्यपातयत् हिंसकः हस्तदारेच्छ दीनान् दानं प्रवीटकः चाण्डालविरता नित्यं पाशहस्तस्वसङ्गतः येन वेश्यागुसङ्गेन पितृं वित्तं तु नाशिदम् एकदा पितरोदाट्यपात्राणि स्वयमाहरत् तत्पदा कृष्णरमणः प्रचेतनहीनो रुदः वन्द्यत्वं तु समीचीनं कुपुत्र दुःखदायकः क्व तिष्ठामि क्व गच्छामि क्व मे मुखं व्यवह्येत् प्राणसजामि दुःखेन हा कष्टं मम संस्थितं तदानीं तु समागत्य ज्ञानसंयुतः बोधयामास जनकवैराग्यं परिदर्शयन् असरखलु संसारदुःखरूपी विमोहः सुतकस्य धनं कस्य स्नेहवान् जलितानिशम् अचेतनस्य सुखं किञ्चित् न सुखं चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनेरेकान्तजीविनः मुञ्चज्ञानं प्रजारूपं मोहोदनरगैगतिः विपतिष्यति देहयम सर्वं त्यक्त्वा वनं व्रज तद्वाक्यं तु समाकर्ण्य तन्तुकामकृता प्रवृत्ति किं कर्तव्यमणेताद तत्त्वं द्वादश सविस्तरम अन्तकोऽपि स्नेहपाशे बत्त अङ्कुरहंसरः कर्मणा परितो द्रोणं मामुत्तरदयानिदे कोहनवच देहास्ति मांसरुधिरे अभिमतिं त्यजत्वं जाया सदाजुषु सदा ममता विमुञ्च अश्यानिशं च कथितं क्षणभङ्गनिष्ठं वैराग्यरागरसिको भगवभक्तिनिष्ठः धर्मं भजस्व सर्वं त्यजलोकधर्मान् सेवस्व साधुपुरुषान् जहि कामदृष्टाम् अन्यस्य दोषगुणचिन्तनमाशु मुक्त्वा सेवा खदरसमहो सेवा खदारसम् अहो निद्रां पिबत्वम् एवं सुतक्ति वसदो अभि प्रथम विहाय यादव वनम स्थिरमधिर पदषष्टिवर्षः युक्तो हरिरणदलम परिच्छत्य यासो श्रीकृष्णमाबलेदं दशमस्य पाठते इति श्रीपद्मपुराणे उत्तरकाण्डे श्रीमद्भागवत महात्म्ये विप्रमोक्षो नाम चतुर्थोऽध्यायः श्री हरिनमः गोपिकार्जुनस्मरण गोविन्द गोविन्द पादपञ्चमाध्यायः शोधवाच पितृपरिते तेन चरणिताडिता प्रथम क्ववित्तम तिष्ठति पुरुहि हनिष्य नर्तया न चेत् एतत्वाक्यसन्त्रासन् चरञ्जाद्पुत्रदुःखतः कोऽपि पादकृतो तातो जैन सा निरन्तरं कदा वकर्णस्यत्र यात्रात्वं निर्गतो योगः संस्थितः न दुःखं न सुखं नस्य तस्य न वैरिणाभिपान्तवः तुन्दुगारिगृहादिष्टत् पञ्चपञ्चामृतव्रतः अत्युग्रकर्मकर्ता च तत्पोषणं विमूढतिः एकदा कुरडास्तास्तु पोषणानभिलुप्सवः ततत्त्वं निर्गतो गेहातु कामान्तो मृत्युमस्मरण्यं यतस्ततश्च संवृत्य चित्तं वित्तं भस्मपुनर्गतः ताभ्यः अयच्छत् सुवस्त्राणि पोषणानि खीयन्ति च अहोपित्तचयम दृष्ट्वा रात्रौ नार्यो यचारयन् चौर्यं करोत्यसौ नित्यमदो राजा गृहीष्यति वित्तं हृत्वा पणश्चैनं मारयिष्यति निश्चितम् अदार्थगुप्तये गुणमस्माभिः किं न हन्यते निहत्य नम गृहीत्वार्थं यास्यामि यत्र कुत्रचित् यदीता निश्चयं कृत्वा सुप्तं सम्बुद्ध्य रश्मिभिः पाशं कण्ठे निधायास्य तन्मृत्युमुपचक्रमुः तदं न ममारासौ चिन्तायुक्तस्तथा भवन् तप्ताङ्गारसमूहंश्च तन्मुखे हि विचिक्षुभः अग्निज्वालादिदुःखेन व्याकुलो निधनं गतः तं देहमुमुचुर्गते प्रायसाहसिका स्त्रियः न ज्ञातं तत्र कस्यं तु केनापेतं तदैव च लोके पृष्टा वदन्ति स्म दूरं याद प्रियो हिनः आगमिष्यति वर्षे अस्मिन् तत्र लोभो विकर्षितः स्त्रीणां च नैव तु विश्वासम् स्त्रीणां नैव तु विश्वासं दुष्टाणां कारयद्बुधः विश्वासै अस्थितो मूढः स दुःखैः हि परिभूयते सुधामयं वचो यासां कामिनं रसवत्तनं हृदयं सुरदाराभं प्रिय को नाम योषितं संहृत्य वित्तं दायादाः कुलडा भगवत्रकः तुन्दुघारी बभुवाद महान् प्रेत कुकर्मदः पात्यरूपधरो नित्यं दावन्तशतिषु अन्तरम सीतातप परिकृष्टः निराहार पिपासितः न लेभे शरणं क्वापि सा देवेति मुहुर्वदन् यत्कारणे गोकर्णः मृदं लोकात् अबुध्यते अनदन्तं विदित्वै भकाया शतमशिकरत् तस्मिन् स्थिते तु संजाति तत्र शातम् अवर्तयत् एवं ब्रह्मणः स गोकर्णः स्वपरं संयोपयमन् अत्र गृहाद्
रातो गृहांगणे सप्तम एवं ब्रह्मण सगोकर्णः स्वपुरं समुपेयमाण गातो गृहांगणे सप्तम आहुदालक्षत परहि अत्र सप्तम सविज्ञाह्य तुन्दुकारी स्वपान्तवं यशि दर्शयामास महारौत्रं बभुः सकृन्वेष सकृतस्तिः सकृच्चः महिषा भवत्ते सकृतिन्द्र सकृच्चाग्निः पुनश्च पुरुषा भवत्ते ऐवरित्यमिदं दृष्ट्वा गोकर्णः धैर्यं संयुतः अयं दुर्गदिकः क्वाभिः निश्चित्याद तमप्रवृत्ते गोकर्णवाच कास्तमुक्रदलो रात्रौ कुतो यादो अशामिमां किं वा प्रेतपिशाचो वा राक्षसासीदि संसदः सुदुवाच एवं पृष्ठ सदार्देन रोदच्चैः पुनः अशक्तो वचनचारः संज्ञा मातुं चकारः तदा निचलो प्रलं कृत्वा गोकर्णस्थम् उदरीयत् तच्चैकातपापासव प्रवक्तं वचक्रमे वेदोवाच अहं प्रातत्वती अस्मि तुन्दुकारिति नामधः स्वकीयेनैव दोषेण ब्रह्मत्वनाशितं मया कर्मणा नास्ति संख्या मे महाज्ञाने विवर्तिनः लोकानां हिंसक स्वाहं श्रीवदुःखेन मारितः अथ प्रेतत्वमावन्नः दुर्दशां च वहाम्यहम् आदाहरण देवामिहे दैवादेन फलोदयात् अहो पन्तकृपा सिन्तो प्रामदा प्रादर्मामाशु वार्षिक गोकर्णवचनं सत्त्वादस्मै वाक्यमादा प्रवृत्ते गोकर्णवाच तदत्तं तु गयापिण्डो मया दत्त्वा विदानतः तत्कथं नैव मुक्तासिः सममाश्चर्यमिदं महत् मया शातान्न मुक्तिश्चेत् उपाय नापरस्तिः किं विधेय मया प्रेत तत्त्वमद सविस्तरम् वेदवाच गया सत्य सदैनापि मुक्तिर्मेण भविष्यति उपायम् अपरं कश्चित्त्वं विचार्य साम्प्रतं वेदवाच गया सत्यमसदैनापि मुक्तिर्मेण भविष्यति उपायम् अपरं कञ्चित्त्वं विचार्य साम्प्रतम् एतत् वाक्यमाधन्य गोकर्णो विस्मयं गतः सतसत्तेन मुक्तिश्चेत् तासात्यं वचनं तपः इदानीं तु निजं स्थानमादिष्ट प्रेतकल्पयः तन्मुक्तिसाधकं किञ्चित् आचरिष्ये विचार्य च तुन्दुकारी निजस्थानं देनादिष्टस्तदो गतः गोकर्णचिन्तयामास तां रात्रिं न तदत्यघात् प्रातस्तमागतम् दृष्ट्वा लोकः प्रीत्या समागतः तत्सर्वं गदितं तेन यज्जातं च यथा ऋषि अवित्वं संयोगनिष्ठाश्च ज्ञानिनः ब्रह्मवादिनः तन्मुक्तिं नैव ते अपश्यन् पश्यन्त शास्त्रसञ्चयान् तद् सर्वैः श्रूयते वाक्यं तन्मुक्तं स्थापितं परम् गोकर्णस्तम्भं चक्रेषु जवेकस्य वै तथा दुःख्यं नमो जगत्साक्षिण ब्रूहि मे मुक्तिहेतुकं यत्सुरतच्छ्रुत्वा दुर्धसूर्यसूर्यमुक्त्याप्यभाषत श्रीमद्भागवतमुक्तिः सप्ताहं शभाषणं गुरु इति सूर्यवचः सर्वे धर्मब्रुवन्तु विश्रुतं सर्वप्रमाणप्रयत्नकर्तव्यं सुगरं तिदं गोकर्णनिश्चयं वाचनार्थं प्रवर्तितः तत्र संश्रवणार्थाय देशग्रामजना ययुः पङ्क्वान्तवृत्तबन्धश्च देभिः पावक्षयाय वै समाजस्तु महान् जाते वेदेव विस्मयमोखार्गः यदि वासनमास्तायः गोकर्ण कथयत्कथां सप्रयताभिः तदा आयातः स्थानं पश्यन्निधस्ततः शब्दग्रन्थितं अत्र पश्यत् केशकमुच्छितं तन्मूलचित्रमाविश्य श्रवणार्थमस्ते दोह्यसौ आतुरूपी स्थितिं अर्थमाशक्त वंशमाविशत् वैष्णव ब्राह्मण मुख्यम स्वदारं परिकल्प्य सह ब्रह्मस्कन्दतः शब्द स्पष्टम् आख्यानं तेन च कथवृत्तोति नान्ते रक्षित अवगता तदा चित्रं बभूवः वंशैकग्रन्थिभेद अभूत् सशब्दं पश्यतां सतां यदि अग्नि तथा सायं तृतीयग्रन्थिभेदनं तृतीय अग्नि तथा सायं तृतीयग्रन्थिभेदनम् एवं सप्तदिनश्चैव सप्तग्रन्थिविभेदनं कृत्वा श्रवणात् प्रेरितं जहो दिव्यरूपधरो जातस्तुरसिद्धमण्डितः वेदवासकणश्यामो मुगुडिकुण्डलान्वितः अनापराधं सत्य गोकर्णमिति चाप्रवृत्ते तयाहं प्रोक्षितवन्तो कृपया वेदकस्मणः धन्य बाहुपति वार्ता प्रेम पीडा विनाशिनी शब्दः अपि तदा
धन्यबाहुति वार्तप्रतिपीडा विनाशिनी शब्दः वितदा धन्यः कृष्णलोकत् बलप्रदः खन्वन्ते सर्वपापानि शब्दः श्रवणे सिद्ध्यते अस्माकं प्रणयं सत्यः अस्माकं प्रणयं सत्यः कदाचित् शब्दः वितदा धन्यः कृष्णलोकः बलप्रदः खन्वन्ते सर्वपापानि शब्दः श्रवणे स्थितः अस्माकं प्रणयं सत्य कदाचित् करिष्यति आत्र शुष्कं लघुस्थलं वाङ्मणकार्यकर्मभिः आत्र शुष्कं लघुस्थलं वाङ्मणः कर्मभिः स्कृतं श्रवणविदहेत् पापं पापकः समितो यदा अस्मिन् वै भारतवर्षे सूर्यदेव संसदि अगदा श्रावणं समय निष्फलं जन्म कीर्तितम किं मोहद दक्षिणेन सुपुष्टेन बलियसः अतृपेण शरीरेण सुखशास्त्र कदामिनः अस्तिस्तम्भस्नायुबद्धं मांसशोणितलेपितं सर्ववर्णत्वं दुर्गन्धं पात्रमूत्रपुरुषयोः जराशोकविभाकत्वं लोकमन्त्रमादरं दुष्परं दुत्तरं दुष्टं सदोषं क्षणभङ्गरं कृमिवट्टुपस्पसंख्यान्तं शरीरमिति वर्णितम् अस्थिरेण स्थिरं कर्मः कुतो अन्य उदयं सातयन्न हि यत्प्राद संस्कृतं चारणं सायं तस्य विनश्यति तदीयरससंपुष्टे कायिकानामनित्यदा शब्दः श्रवणालोके प्राप्यते निकटे हरिः हदोः दोषनिवृत्त्यर्थं येदेव हि साधनं बुत्पुता यवदो येषु मशका इव जन्तुषु जायन्ते मरणा एव कदा श्रवणवर्जितः जडस्य शुष्कवंशस्य अत्र सः ग्रन्थि विभेदनं चित्रं किमु तदा चित्तं ग्रन्थिभेदो कदा श्रवात् विद्यते हृदय ग्रन्थिचित्तन्ते सर्वसंशयः श्रीयन्ते चासि कर्माणि शब्दः श्रवणे कृते संसारकात्मालेव प्रक्षालन पडीयसि कदा चित्तं आदति स्थिते चित्ते मुक्तिरेव बुद्धि स्मृता एवं प्रबोधि वै तस्मिन् ब्रह्माण्डमाहमत् तदा वैकुण्ठवासिभिर्युक्तं प्रस्फुरत्तिमण्डलं सर्वेषां पश्यतां बेज विमानं तुन्दुलिसुधः विमाने वैष्णवानपेक्षः गोकर्णो वाक्यम् अब्रवीत् गोकर्णोवाच अत्र बहवः सन्ति स्वदारो मम निर्मलः आनिदानि विमानानि न देशं ह्योपत्ततः श्रवणं समभागेन सर्वेषाम् इह दृश्यते फलभेद कुतो जातः प्रब्रुवन्तु हरिप्रियाः हरिदास ऊचुः श्रवणस्य विभेदेन बलभेदो अत्र संस्थितः श्रवणं तु कृतं सर्वे न तथा मननं कृतम् बलभेदस्ततो राधो भजनादपि मानदः शब्दरात्रमुपश्यैव प्रेदेन श्रवणं कृतमणदादि तदा देन स्तरसित् हृदं विषम् अतृढं च हदं ज्ञानं प्रमादेन हदं शुद्धं सन्दिग्धो हि हदो मन्त्रः व्यक्तचित्तो हदो जपः अवैष्णव हदो देशो हदं शास्त्रम् अवात्रगम हदमश्रोत्रिये निदानमनाचारं हदं कुलम विश्वासं गुरुवाक्येषु स्वस्मिन् दीनत्वपावना मनदोषचयश्चैव कदायं स्थलापतिः मदिः एवमादिकृतेश्चात् तदा वै श्रवणे फलं श्रवन्ते सर्वेषां वैकुण्ठे वसति ध्रुवं गोकर्णदव गोविन्दो गोलोकं दास्यति स्वयं यमुक्ता ययु सर्वे वैकुण्ठं हरिकीर्तनाः श्रावणे मासे गोकर्णः कदा मोचे तदा पुनः शब्दरात्रपति भूयः श्रवणं वै तैः कृतं पुनः कदा समाप्त यज्जातं स्वयं तच्छनाथः विमानैः सकभक्तिश्च हरिराविर्बभूवः जय शब्द नव शब्दस्तत्रासन्न बहवस्तदा आञ्जनेयत्वनिं चक्रे हर्षा तत्र स्वयं हरिः गोकर्णं तु समालिङ्ग्य अकरोत् स्वसदृशं हरिः श्रोत्रमन्यान् गानश्यामन् पीतकौशेयवासः क्रीडिनः गुण्डिनस्तदा चक्रे हरिक्षणात् तत्राम्यस्तिदास्देवः आस्वचण्डालजातयः विमाने स्थापितास्ते दे ब्रह्मणे स्थापितास्ते अभिः गोकर्णकृपया तथा प्रेषितः हरिलोके यत्र गच्छन्ति योगिनः गोकर्णस्य गोपालो गोलोकं गोपवल्लभं कदा श्रवणः प्रीतः नदीयो भक्तवत्सलः भक्तवत्सलाः अयोध्यावासिनः सूर्यः यथा साम्येन सङ्गतः तथा कृष्णेन नीता गोलोकोपयोगिदुर्लभं यत्र सूर्यस्य सोमस्य सिद्धानं न गति कदा तं लोकं हि गतस्थितो श्रीमद्भागवतप्रभाते प्रुमात्रदे किं बलवन्तमुज्ज्वलं शब्दः यज्ञेन कदा सुसञ्चितं हरिण गोकर्ण कदा शरः ये हि प्रीतस्य ते गर्भगता न भूयः वादाम्बुपर्णाशनदेहशोषणैः दवभिरुक्रे संचितैः योगश्च संयान्ति न तां गतिं वै
सप्ताह कदा श्रवणेन यान्ति द्याम् इतिकासमेवं पुण्यं शान्ति शाण्डिल्याभि सुमुनीश्वरः पठते चित्रकूटस्थो ब्रह्मानंद परिप्रदः आख्यानं एतत् परमं पवित्रं शुद्धं सकल्पै वितहे तगौगं शास्त्रे प्रयुक्तं पितृप्तिमावहेत् नित्यं सुबाणात्ता गुणरूपं च इति श्रीपद्मपुराणे उत्तरकाण्डे श्रीमद्भागवत महात्म्ये गोकर्णं मोक्षवर्णनं नाम पंचमाध्यायः श्री नमः शरी नमः गोपिका जीवनस्मरणं गोविंद गोविंद अधषष्ठाध्यायः कुमारवचः अदिते सम्प्रवक्ष्यामः शब्दः श्रवणे विधिं सखायर्वसभिश्चैव प्राय सात्य विधिस्पृतः दैविज्ञं तु समाहूय महत्त्वं प्रच्येत् यत्नतः विवाहिकातृशं वित्तं तादृशं परिकल्पयेत् नवस्यास्मिनर्जाौ च माघशिष्य शुचिर्नवाः एते मास कदारम्भे श्रोत्रणं वक्षदोचकः मासानं विप्रहेयानि तानि त्याज्यानि तत्पतः सहायश्चेतरे तत्र कर्तव्य स्वत्यमाश्च ये देशे देशे तदा सेयं वर्तः अत्र प्रश्य प्रयत्नतः भविष्यति कदा छात्र आगन्तव्यं कुटुम्बिभिः दूरे हरिकदा चेचित् दूरे चाच्युतकीर्तनः स्त्रियः सूत्रात्यो ये च तेषां बोधो यदो भवेत् देशे देशे विरक्ता ये वैष्णवः कुरुतनोत्सुकः तेषैव पत्रं प्रेष्यं चेत् तत्लेखनमिति ऋतं सदा समाजो भविदशब्दात् सुदुर्लभः अबुलरसुरवैव कथा छात्र भविष्यति श्रीभागवतप्रियश्वरवर्णाय रसरमणः मबन्धश्च तदा शीघ्रमायात् प्रेमतत्परः नावकाश कदाचित् चेद्दिनं मात्रं तदावित् सर्वदा गमनं कार्यं क्षणोत्तैव सुदुर्लभः एवम् आहरणं देशं कर्तव्यं निवनेन सह आगन्तुकाणां सर्वेषां वासस्थानानि कल्पयेत् ते वापि वने वापि गृहे वा श्रवणं मदं विशाला वसुधा यत्र कर्तव्यं तत् कदा स्थलं शोधनं मार्जनं भूमिर्लेपनं पादमण्डलं गृहोपस्करमुत्तृत्य गृहकोणे निवेशयेत् अर्वा पञ्चाहत बलदास्तीर्णानि प्रमलयेत् कर्तव्यमण्डपप्रत्यहे कदलीकण्ठमण्डितः फलपुष्पतलैर्विश्वक् विधानेन विचार्जितः चतुर्दिक्षु प्रजारोपो बहुसम्पत्तिराजितः पूर्तं सप्तैवलोकस्थः कल्पनीय सविस्तरं देशविप्रः विरक्ताश्च स्थापनीय प्रबोध्य च पूर्वं तेषाम् आसनानि हे कर्तव्यानि यदोत्तरं वक्तुः ततः दिव्यमासनं परिकल्पयेत् उदङ्मुखो भवेत् वक्ता स्वदा वै प्राङ्मुखस्तदा प्राङ्मुखश्चेत् भवेत् वक्ता स्वदा चोदङ्मुखस्तदा अथवा पूर्वदिक्तेय पूजपूजकमत्यतः श्रोत्रणम् आगमे प्रोक्ता देशकालादिकोऽपि हि विरक्तवैष्णवो विप्रो वेदशास्त्रविशुद्धिकृत्य दृष्टान्तकुशलोधीरः भक्तकार्यादिनिस्पृहः अनेकधर्म अभिप्रान्तः स्त्रीणः पाखण्डवादिनः सुखशास्त्रकथोच्चारे त्याजास्ते यदि पंडितः वक्तुपार्श्वे सहायात्मान्यः स्थाप्य सदाविदः पंडितसंशयच्छेदः लोकबोधनतत्परः वक्ता सौरं कर्तव्यं दिनात्तर्वाक् पदार्थया ऋणोदयासौ निर्वत्य शौचं स्नानं समाचरेत् नित्यं संक्षेपः कृत्वा सन्ध्याद्यं स्वं प्रयत्नतः कदा विघ्नविघाताय गणनादं प्रयोजयेत् संस्थाप्य स्वत्यर्थं प्रायश्चित्तं समाचरेत् मण्डलं च कर्तव्यं तत्र स्थाप्य हरिस्ततः कृष्णमूर्त्यस्य मन्त्रेण चरेत्पूजा विधिं क्रमात् प्रदक्षिणं नमस्कारान् भोजान्ते स्तुतिमाचरेत् संसारसागरे मग्नं दीनमां करुणानिधे कर्ममोहगृहीतङ्गं मामुत्र महाभारत संसार सागरे मग्नं दीनमां करुणानिधे कर्ममोहगृहीतङ्गं मामुत्र भवार्णवात् संसार सागरे मक्तं दीनमां करुणानिधे कर्ममोहगृहीतङ्गं मामुत्र भवार्णवात् श्रीमद्भागवतस्यापि तदा पूजा प्रयत्नतः कर्तव्य विधिना प्रीत्या दोपदेव समन्विता फलस श्रीबलं दत्त्वा नमस्कारं समाचरेत् श्रीमद्भागवतस्यापि तदा पूजा प्रयत्नतः कर्तव्य विधिना प्रीत्या दोपदेव समन्विता अस्तु श्रीबलं दत्त्वा नमस्कारं समाचरेत् श्रुतिप्रसन्नचित्तेन कर्तव्य केवलं ततः श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाद मुक्त्यर्थं भवसागरे मनोदमदीय अयं सबल सर्वदा त्वया निर्विघ्नैव कर्तव्यो तासो अहं तव केशव एवं तेन वचप्रोच्य भक्तारं छाद पूजयेत् एवं तेन वचप्रोच्यः भक्तारं छाद पूजयेत् सम्भूष्य वस्त्रभूषादिभिः पूजान्ते तं च संस्तवेत् सुखरूपप्रदक्त्य सर्वशास्त्रविशारद
यद् कदा प्रकाशेन मदज्ञानविनाशीय सुखरूपप्रबोधज्ञ सर्वशास्त्रविशारद यद् कदा प्रकाशेन मदज्ञानविनाशीय सुखरूपप्रबोधज्ञ सर्वशास्त्रविशारद यद् कदा प्रकाशेन मदज्ञानविनाशीय तदक्रे नियम पश्चात कर्तव्यः शेषे बुधः शब्दरात्मं यदा शक्त्या धारणीयस्य एव हि वर्णं पञ्चविप्राणं कदा भङ्गनिवृत्तये कर्तव्यं तैर्हरित्यप्यं पादशास्त्रविद्यया ब्राह्मणं वैष्णवं चान्यस्तदा कीर्तनकारिणः लत्वा सम्भुज्य दग्धज्ञः स्वयमासनम् आविशेत् लोकवित्तधनाकार पुत्रचिन्तां तस्य च कदाचित् सत्तमतिः स तवेत्कर्णाम् फलम् उत्तमम् सूर्योदय सूर्योदयम् आरभ्य सातत्रिप्रहरान्तकम् कदा विराम कर्तव्यम् मध्याह्ने खड्गात्पयं तत्कदामनु कार्यं वैः कीर्तनं वैष्णवस्तदा मलमूत्रचयत् हि लक्वाहार सुगावहः आविष्यानेन कर्तव्य एकवारं कदा तेन अवश्य शब्दरात्रं है साक्त शब्दरात्रं है अवश्य शब्दरात्रं है सारे अवश्य शब्दरात्रं है शक्ति चेत सुनियात् तदा तद्बाणं फयबाणं कृत्वा वै सुनियात् सुगम बालाहारेण वा वयम् एकमुक्तेन वा पुनः सुखसाध्यं भवेत् यत् कर्तव्यं श्रवणाय तत् भोजनं तु वरमन्ये कदा श्रवणकारकं न भवासः वरभक्तः कदा विघ्नकरो यदि हि शब्दः प्रतिनां वंशं नियमान् शृणु आर्धः विष्णुदीक्षाविहीनानां नाधिकार कदा शभिः ब्रह्मचर्यमादसुप्तिः पत्रावल्यं च भोजनं कदा समोत्तभक्तिं च कुर्या नित्यं कदा वृद्धित्तितलं मदोदैलं च परिष्टानं तथैव च पावदष्टं पद्यशतं दह्या नित्यं कदा प्रति कामं क्रोधं मदं मानं मत्सरं लोभमेव च ताम्बं मोहं तदा द्वेषं सूर्यदोरयस्य कदा प्रतिहिते वेदवैष्णवविप्राणं पूर्वोपप्रतिनं तदा श्रेयाजमहदां निन्तां वज्रयत्यः कदा प्रति अजस्फलां त्यजं लेच पतितप्रात्यकैस्तदा वेदबाह्यश्च न वदेत्य कदा प्रति सत्यं सत्यं दयां मौनमार्जवं प्रणयं तदा उदारमाणसंवासुदेव कुर्यात् कदा वृद्धिः हरिसश्च शरीरज्ञनिर्वाक्य पापकर्मवान् अनवद्यमोक्षकामः शृणुयाश्च कदामिमाम् अपुष्पकाकवन्त्यश्च वन्त्याया च मृतार्पकः एव शवत्कल्पः च या नारिः तदा तया श्राव्या प्रयत्नतः पदे दशविधिना श्राव्ये तदक्षयतरं भवेत् अत्युत्तमा कदा दृष्ट्या कोडियज्ञं बलप्रदम् एवं कृत्वा वेदविधिम उद्यापनं मदापरिवदच्छेत् जन्माष्टमी व्रतमिव कर्तव्यं फलकाङ्क्षिभिः अकिञ्चनेषु भक्तेषु प्रायुः नोत्यबणाग्रहः श्रवणेनैव बोधस्ते निष्कामवैष्णवायतः एवं नखाहयज्ञास्मिन् समाप्ते श्रोतव्यस्ततः पुस्तकस्य च भक्तश्च पूजा कार्यादिभक्तितः प्रसाद तुलसीमाला स्वतृप्त्याश्चादीयतम प्रदङ्कतारललितं कर्तव्यं कीर्तनं ततः ते सप्तं नमः सङ्गसप्तं चकार यत् विप्रत्याचकेभ्यश्च वित्तमन्नं च दीयतम विरक्तश्चेत् भवेत् छोर्दा गीता वाचा पर्याहणि प्रस्तच्छेत् तदा होमः कर्तव्यः कर्मशान्तिये प्रतिश्लोकं तु जुहियात् विधिना दशमस्य च पायसं साधु सर्वश्च हतलानादिकसञ्चितम् अथवा हवनं कुर्यात् गायत्र्या समाहितः तन्मन्यत्वात् परस्पराणस्य परमस्य तन्मयात्वात् प्राणस्य परस्मस्य च तत्पदः होमासक्तौ बुधौ हौम्यं तद्य तत्फलभविष्यत्तये नानाचित्रनिरोधार्थं न्यूनाधिकस्थानयोः दोषयोः प्रशमार्थं च हरिनाम सकर्षकं तेन स्यात् सफलं सर्वं नास्त्यस्मात् अधिकं यतः
दोषे प्रस्मात्तं च पठे नाम सकसकं तेन स्यात् सफलं सर्वं नास्ति अस्मात् अधिकं यतः द्वादशब्राह्मणान् पश्चात् पोषयन् मधुवाय सहे तद्यसवर्णं च महाव्रतपूर्णतः केदवे सक्तपडत्रयमिदं स्वर्णसिंहं विदाय च तत्रास्य पुस्तकं स्थाप्य लिखितं ललिनाक्षरं सम्मुच्य संभोजावाहनाद्यैस्तत्तोपचारे सदक्षिणम् वस्त्रभूषणगन्धात्यः भोजिताय प्रयदात्मने आचार्याय सुधीर्दत्त्वा मुक्तस्यात् भवन्तरेः एवं कृते विदनेव च सर्वसारेण एवं कृते विद्याने च सर्वपापनिवारणाय वरदं स्यात् पुण्यं तु श्रीमद्भागवतं सुखं धर्मकामत्र मोक्षाणां साधनं स्यान्न संशयः कुमारौचहम् ईदेकं सर्वं किं भूयः शोधमिच्छसि श्रीमद्भागवतेनैव भुक्तिमुक्तिखरस्थिते भुक्तिमुक्तिखरस्थिते सदुवाच त्यक्त्वा महात्मा प्रोषर्भागवतीं कदां सर्वपापहरां पुण्यं भुक्तिमुक्तिं प्रदायिनीं शृण्वतां सर्वभूतानां सप्ताहं नियतात्मनाम् यदा विधि तदा देवं दुष्टभः पुरुषोत्तमं तदन्तेः ज्ञानवैराग्यो भक्तीनां पुष्टताय परा कारुण्यं परमं सावत् सर्वभूतमनोहरं नारदस्य कृपात् नारदस्य कदा तावत् सत्य स्वीयमनोदेः पुलकीकृत सर्वाङ्गं परमानन्दसम्प्रदः एवं कथं समाकर्ण्य नारद भगवत्प्रियः प्रेमकथकथिका वाच मदानुवाच कृताञ्जलिः आदवाच तन्यस्मानुकृतास्मि भवद्भिः करुणापरिः अद्य मे भगवान् लब्धः सर्वपापहरो हरिः श्रवणं सर्वधर्मेभ्यो परमन्ये नवोदनः वैकुण्ठस्थो कृष्ण वैकुण्ठस्थो यद् कृष्णः श्रवणाद्यस्य लभ्यते सुदुवाच एवं प्रपदिवैत तत्र नारदे वैष्णवोत्तमः परिभ्रमणसमायुधः सुखः योगेश्वरस्तदा तत्र एव षोडशवार्षिकस्तदा व्यासात्वजानमहाप्तिचन्द्रमाः कदावसाने निजिलाभपूर्णः प्रेम्णा पठन् भागवतं शनैः शनैः दृष्ट्वा सदस्यः परमोदतेजसं सत्यसमुत्थाय तदुर्महासनं नित्यस्वरशिंस्तम् अभूषयद् दृष्ट्वा सदस्यः परमोदतेजसं सत्यसमुत्थाय तदुर्महासनम् सुदुवाच एवं प्रभुदिवै तत्र नारदः वैष्णवोत्तमः यत्परिभ्रमणसमायुधः सुखः योगेश्वरस्तदा तत्र एव षोडशवार्षिकस्ततः व्यासात्मजो ज्ञानमहाप्तिचन्द्रमः कदावसाने निजलभपूर्णः प्रेम्णा पठन् भागवतं शनैः शनैः दृष्ट्वा सदस्यः परमोदतेजसं सत्यसमुत्थाय तदुर्महासनं प्रत्यस्वरशिस्तम् अभूषयत् सुखं सुधा अवदत् संश्रुतामलां गिरम् शिशुवाच निगमकल्पतरुर्कलियुगं फलं सुखमुखाद् अमृतद्रव संयुतं पिबत भागवतं रसमालिके मुहुर्मुहुः रसिकापो विभावुकाः धर्मपुरजितकैतवत्र परमनिर्मत्सरणं सदं धर्मपुरजितकैतवत्र परमनिर्मत्सरणं सदं वेद्यं वास्तवम् अत्र वस्तु शिवदं तावत्रय उन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सत्यो हृत्यावदत्यते अत्र गतिविशेषुष्विस्तक्षणात् श्रीमद्भागवतं पुराणतिलकम् श्रीमद्भागवतं पुराणतिलकं यत् वैष्णवानां दलं तस्मिन् पारमांस्यम् एवम् अमलं ज्ञानं परं केदि यत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यम् आविष्कृतं तत्शृण्वन् प्रबुधने विचारणपरो भक्त्या नरः स्वर्गे सत्ये च कैलासे वैकुण्ठे स्वर्गे सत्ये च कैलासे वैकुण्ठे नास्तें रसः आदपिबन्त स्वर्गे सत्ये च कैलासे वैकुण्ठे नारदस्य स्वर्गे सत्ये च कैलासे वैकुण्ठे नास्तेयं रसः आदपिबन्त सद्वाक्या मम मुञ्चत् कथचित् सुदुवाच एवं प्रवाणे सत् वादरायणः मत्य सवायं हरिराविरासीत् प्रह्लादफल्गुत्तव पाल्गुणादिभिः वृद्धत् स्वरशिस्तं
अबोज यस्य दान दर्शा प्रसन्न मखदासने हरिम देव चक्रे कीर्तनम अकदस्तदा ओ भवन्यम कमलासनस्तु तत्र गमत् कीर्तन दर्शनाय तत्र गमत् कीर्तन दर्शनाय प्रहलाद स्तारधारी तरल कथित यच्छ उत्तम कामसेदारी वीणा इंद्र प्रहलाद स्थानधारी तरल गजयो छत्व कामसेदारी वीणाधारी सर्वश्रेष्ठ कुशलतया रागत अर्चना सुधवाचे एवं प्रवाणी सती बादल एनव मध्य सभायां हरिराभिदासित प्रहलाद फलयोत्तव पाल्गुणादिभिः सर्वश्रेष्ठम अभोज यच्छ दान प्रसन्नं महदास्तने अरिन्दे चक्रे कीर्तनम् अकृतस्तदा भवो भवन्य कर्मासानस्तु तत्र कमत् कीर्तन दर्शनाय प्रहलादस्थानधारी तरलगजया च उत्तम कामसेतारी बीनाधारी सर्वश्रेष्ठ कुशलतया रागतार्जुन भूत इंद्र अवादीन मृदंगम जय जय सुगरः कीर्तने दे कुमारः यत्राग्रे भाववक्ता सरसाचलया व्यासपुत्र बभूव अनन्तमत्यत्रिकमेव तत्र भक्त्यादिगानम् नडवत्सुदेजसाम् अलौकिकं कीर्तनम् एतदेक्ष्य हरिप्रसन्नाभि प्रवृत्तत् मत्त वरं भावप्रदातो गुणत्वम प्रेरः कदा कीर्तनतो अस्मि साम्प्रतम सत्वेदिः तत्वाक्यमार्थ अधिप्रसन्नः प्रेमत्र चित्त हरिमुच्यते नखः गादासच्च सर्वभक्तर्यभिस्त्वया भाव्यमिति प्रयत्नात् मनोरथायं परिपूरणीयस्तदेति चक्वान्तरतीयताच्युतः तदा अनुमत्तचरणेषु सदः सुखादीनवि तावसंश्च अदपहृष्टः परिनष्टमोहः सर्वे इहो वेदकथामृतास्ते भक्ति सदाप्सिं सकसेद सकरक्षिता शास्त्रे स्वकीय विद्वदा सुखेन अहो अहो हरिर्भागवतस्य सेवनते चित्तं समायाति हि वैष्णवानां दारिद्र्य दुःख वरदाहितानां माया पिशाचि परिवर्तितानां संसार सिन्धौ परिवर्तितानां परिबाधितानां क्षमाय वै बाहोदं प्रगच्छति शृणुवाच सुखेन त्वं हतादाक्ते भोगर्णेन तदा पुनः स्वशेय तदा रामचिन्ति मे संशयं शृणुवाच सुखेन त्वं हतादाक्ते भोगर्णेन तदा पुनः स्वशेय कदा रामचिन्ति मे संशयं त्वमम् श्रीसुदवाच आकर्षण निर्गमात् त्रिंशत् वर्षाधिकमुद वर्षाधिककदे खलु नवमिद नवस्य च कदारम्भं स्वर्गरत् परीक्षित श्रवणान्ते च वर्षत् श्रवणान्ते च खलु वर्षसदत्वये सुत्तं सचो नवम्याच्च तनुज अकदयत् कदा में अस्याभि तस्मादपि खलु प्रादत्व अस्मादपि फलो प्राप्ते तस्मादपि फलो प्राप्ते त्रिंशत् वर्षगदे सति वोचरुज्ये सिते पक्षनवम्यां ब्राह्मणसुतः इत्येतत् समाख्यातं यत्पृष्टहं त्वयानघ खलु बाहवदि प्रावार्ता इत्येतत् समाख्यातम् इत्येतत् समाख्यातं यत्पृष्टः त्वयानघः खलु भगवति वार्ता भवनोगविनाशिनी कृष्णप्रियं सकलकल्मषनाशनं च मुक्त्यैकहेतमिक भक्तिविलासकारी सन्दकदानघमिदं पिबदादरेण श्लोकहितेतफलशीलेन सेवया किं स्वपुरुषमभिवेक्ष्य पापहस्तं वदति एवं किल तस्य कर्णमूले हरिहरे भगवत्कथासु मम मत्तानि हरिहरे भगवत्कथासु मत्तानं प्रभुरहम् अन्यद्रुणां न वैष्णवानाम् असारे संसारे विषय विशेषंगा उगलति यः क्षणात्तं क्षेमात्तं पिबद सुखकथाश्रवणं श्रवणत्तं क्षेमात्तं पिबद सुखकथा
सुखकदादलसरसुतां किमर्थं व्यक्तं भजत उपदे कुत्सित गदे अर्षद सत्य साक्ष्य श्रवण अर्षद साक्षी श्रवण कदम मुक्ति कदने अर्षद साक्षी श्रवण कदम मुक्ति कदने असप्रवाह संस्थेन शेषुकेन ऋता कदा अंडे संवत्य असप्रवाह संस्थेन शेषुकेन ऋता कदा अंडे संवत्य येन स वैकुंठ प्रभु भवेत् इति च परमगुह्यं सर्वसिद्धान्त सिद्धं सपदि निखितं दे शुक्लाभृष्टं राज इति च परमगुह्यं सर्वसिद्धान्त सिद्धं सपदि निखितं दे शास्त्रपुञ्जं विलोक्य एकति सुखकदादो निर्मलं नास्ति किञ्चित् पिब पर सुखहेदोर् तादृशस्कन्धसारं एदं यो नेतया शृणोति भक्त्या परश्चैनं पतयति शुद्धवैष्णवक्रियतौ सम्यक् यदि करणात् फलं लभेद यादात्यान्नहि भुवने किमाप्यसत्यम् इति श्रीमद्भागवते महापुराणे इति श्रीपद्मपुराणे उत्तरकाण्डे श्रीमद्भागवतमाहात्म्ये श्रवणविधिकथनं नाम षष्ठोऽध्यायः समाप्तमिदं श्रवणात् शब्द समाप्तमिदं श्रीमद्भागवत माहात्म्यम् हरि ओम तत्सत् श्री हरि नमः श्री हरि नमः श्री हरि नमः गोपिका जीवन स्मरण गोविंद गोविंद जय जानेकांत स्वामी जय जय राम राम आंचन स्वामी की जय श्रीमद्भागवते प्रथम स्कंधाद प्रथम अध्यायः जन्मातस्य यतो अन्वयात् तदच्चात्य सावित्र्यस्वलब्धे देवे जन्मातस्य यतो अन्वयात् तदच्चात्य सावित्र्यस्वलब्धे तेने ब्रह्महृदय आदिकवये मुख्यन्ते स्वरयः देजवारी मृदाम यदा विनिमय है यत्र स्वर्गमृषा दामनस्वेन सदा निरस्तो कोहगम सत्यम वरं धीमहि धर्म प्रवजित कैदवत्र परम निर्मत शरणं सदा दामनस्वेन सदा निरस्तो कोहगम सत्यम वरं धीमहि जन्म तस्य यदोन्वयात् तदश्चात् स्वाभिज्ञ स्वराट्य देने ब्रह्म हृदय आदिकवये मुख्यन्ते स्वरयः तेजवारी मृदाम यदा विनिमय यत्र स्वर्गमृषा दामनस्वेन सदा निरस्त कुहकम सत्यम वरं धीमहि दामनस्वेन सदा निरस्त कुहकम सत्यम वरं धीमहि श्री हरि नमः शरण शरण नमः गोपिका जीवन स्मरण गोविंद गोविंद जय जानिकांत स्वामी जय जय राम राम आंजनेय स्वामी की जय इतड़ भागवत महात्म्यं पूर्ति ನಡೆಯುತ್ತೆ राम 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 स्वस्ति प्रजाप्य परिपालयन्तां न्यायेन मार्गेण महिमहिषः गोपुराणेभ्यः सोमस्ते नित्यं लोकाः समस्ताः सुखिनः भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावतः करोमि एतत् सकलं परस्मै नारायणाय इति समर्पयामि सिद्धापदे राम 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 श्री रामनाथ संकीर्तन की जय श्री गोपिका गोविंद गोविंद जय जानिकांत स्मरण जय जय राम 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 महात्म्यं पूर्ति பண்ணி நாளைந்து நம்ம பாகவத பாராயணம் பண்ணலாம் முதல் ஸ்கந்தத்தில் ராம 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 ராம